श्री सरस्वत्यै नमः। अस्माभिः हलन्त्यम् इति सूत्रस्य अर्थः सम्यक्तया अवगतः। हल् अन्त्यम् इति पदद्वयं, तस्य अर्थः उपदेशे अन्त्यं यः हल् वर्णः वर्तते तस्य इत् संज्ञा भवति इति तस्य अर्थः। तर्हि उपदेशः इत्युक्ते किम् इति प्रश्ने सति तत्र उच्यते उपदेशः आद्योच्चारणम्। आद्योच्चारणं नाम प्रथमम् उच्चारणं। केषाम् इति चेत् महर्षि पाणिनि, महर्षि कात्यायनिः, महर्षि पतञ्जलिः, एतैः उक्तं यद्यद् वर्तते तत्सर्वम् उपदेश इति नाम्ना ज्ञायते। तत्र साक्षात् महेश्वरः अपि तत्र स्वीकरणीयः। एवं ततः सूत्रेषु अदृष्टं पदं सूत्रान्तरात् अनुवर्तनीयं सर्वत्र। एतस्य अर्थः अपि अस्माभिः पठितः। सूत्रेषु नाम गतसूत्र अस्मिन् सूत्रे यदि किञ्चित् अदृष्टं पदं वर्तते, उदाहरणार्थं हल् प्लस् अन्त्यम् इति पदद्वयम् आसीत्, किन्तु अर्थकरणवेलायां तत्र उपदेशे अन्त्यं हल् इत् स्यात् इति सूत्रार्थः कृतः। तत्र सूत्रार्थे उपदेशे इत् स्यात् इति पदं कुतः आनीतम्, एतानि पदानि कुतः आनीतानि इति प्रश्ने सति सूत्र वार्तिककारः अथवा वरदराजाचार्यः वदति, सूत्रेषु अदृष्टपदं सूत्रान्तरात् अनुवर्तनीयम्, अन्येभ्यः सूत्रेभ्यः तानि पदानि आनेतव्यानि, तेषाम् अनुवर्तनं कुर्मः इति तस्य अर्थः। अस्तु, अस्मिन् सूत्रे का संज्ञा कृता अस्माभिः? हलन्त्यम् इति सूत्रे अस्माभिः का संज्ञा कृता? इत् संज्ञा कृता। केषाम् इत् संज्ञा कृता? अन्त्यविद्यमानां हल् वर्णानाम् इत् संज्ञा कृता। अस्तु, यदा यदा संज्ञा क्रियते तस्य किमपि फलं स्यात्। या या संज्ञा सा फलवती, यस्य कस्यापि नाम स्थाप्यते तस्य किमपि प्रयोजनं भवति, व्यवहाराय भवति तद् नाम। अत्रापि इत् संज्ञा कृता खलु, इत् संज्ञा कृता। तस्याः इत् संज्ञायाः फलं किम् इति चेत् उच्यते, वस्तुतः हलन्त्यम् इति सूत्रानन्तरं साक्षात् तस्य लोपः इति सूत्रं पठनीयम्। तस्य लोपः वदन्तु। तस्य लोपः, तस्य लोपः। अस्तु, तस्य लोपः। अधुना एतत् सूत्रं त्यजामः, अनन्तरं पुनः अस्मिन् प्रति आगच्छामि अहं। तस्य लोपः सूत्र पदद्वयमस्ति सूत्रे। तस्य इति एकं पदं, लोपः इति अपरं पदं। तस्य इति षष्ठीविभक्त्यन्तं, लोपः इति प्रथमाविभक्त्यन्तम्। अधुना एकः अवगन्तव्यः, सूत्रेषु बहुवारं किं किं द्रक्ष्यते, अस्माभिः किं द्रक्ष्यते, तत्र कदाचित् एकं पदं षष्ठीविभक्तौ भविष्यति, अपरं पदं सप्तमी विभक्तौ भविष्यति, कदाचित् एकं पदं प्रथमा विभक्तौ भविष्यति। यत्र यत्र प्रथमा विभक्तौ यदि पदम् आयाति तत् पदम् आदेशादिकं तत्र आदेशादिकस्य विधानं करोति। यत् षष्ठ्यन्तपदं वर्तते तत् स्थानिं दर्शयति। स्थानिं दर्शयति इत्युक्ते किम्? यत्र आदेशाः भवन्ति तत् स्थानिनं दर्शयति। एतावता क्लियर्? तथा यत् सप्तम्यन्तं पदम् आगच्छति तत् निमित्तं दर्शयति। अस्तु, अत्र तु षष्ठ्यन्तस्थाने वर्तते लोपः इति प्रथमान्तं पदं चेत् लोपः अत्र आदेशः अस्ति।
लोपः तस्य लोपः तस्य कस्य लोपः इति चेत् अर्थः अत्र विव्रियते तस्य इतः लोपः स्यात् तस्य इतः नाम यस्य यस्य इत् संज्ञा विहिता अस्ति अथवा कृता अस्ति तस्य लोपः आदेशः भवति। अनेन सूत्रेण किं क्रियते? लोपः क्रियते। कस्य लोपः क्रियते? अ, इत इतस्य लोप हाँ, इत आदेश लोप भवति। इतः लोपः क्रियते। इत् इत्यस्य लोपः क्रियते। उदाहरणार्थम् ऐ उन् इति सूत्रमस्ति, माहेश्वरसूत्रमस्ति, उपदेशः अस्ति, उपदेशे अन्त्य नकारः विद्यमानः अस्ति, तस्य नकारस्य इत् संज्ञा कृता। अस्तु, इत् संज्ञा कृता किमर्थम्? इत् संज्ञा तु कृता, किन्तु किमर्थं कृता? उच्यते तस्य नकारस्य इत् संज्ञक नकारस्य लोपः कर्तव्यः, तस्य लोपः कर्तव्यः इति अर्थः। एतावता अवगतम्? अस्तु, हलन्त्यम् इति संज्ञासूत्रम् आसीत्। संज्ञासूत्रम् इत्युक्ते किं? संज्ञा संज्ञि सम्बन्धबोधकं संज्ञासूत्रम्। तस्य लोपः इति विधिसूत्रम् अस्ति। विधिसूत्रस्य व्याख्या लिखन्तु, व्याख्यां लिखन्तु। आदेशादि विधायकं सूत्रं विधिसूत्रम्। आदेशादि विधायकं सूत्रं विधिसूत्रम्। अस्तु, एतावता स्पष्टमस्ति। अधुना अस्य सूत्रस्य पुनः किञ्चित् चिन्तनं कुर्मः। तस्य इति सर्वनाम वर्तते। तस्य सर्वनामः किमर्थम् उपयुज्यते? ज्ञायते वा? सर्वनाम्नः पूर्वप्रधानबुद्धिस्तस्य परामर्शित्वम्। यत्र यत्र सर्वनाम उपयुज्यते तेन सर्वनाम्ना किं क्रियते? यत् पूर्वोक्त विषयः, यथा दशरथस्य पुत्रः रामः अत्यंत बलवान् अस्ति, सः वनं गच्छति। अधुना दशरथस्य पुत्रः रामः बलवान् अस्ति इति वाक्यमस्ति। रामः तत्र कर्ता। तस्य एव पुनः परामर्शः यदि कर्तव्यः चेत् मया रामः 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 इति पदं पुनः पुनः न उच्यते। तस्य स्थाने अहं किम् उपयुज्मि? सर्वनाम सः इति। तदेव तस्य कार्यं भवति। पुनः पुनः राम इति शब्दस्य स्वीकारः अत्र न कर्तव्यः। साक्षात् सः इति शब्देन रामः विधीयते। तदेव अत्र कृतं। तस्य इति तत्सर्वनाम्नः षष्ठ्यन्तं रूपम् अस्ति। तस्य तस्य नाम कस्य चेत् इतः। यस्य इत् संज्ञा कृता तस्य इत् संज्ञक वर्णस्य लोपः। अस्तु, अधुना अयं लोपः कः प्रकारः? एतावता स्पष्टमासीत्। तस्य यस्य इकारस्य यस्य इत् संज्ञा आसीत् तस्य वर्णस्य लोपः कर्तव्यः। लोपः कर्तव्यः नाम किं कर्तव्यम् इति प्रश्ने सति पुनः अत्र आयान्तु। अस्ति सूत्रं, वदन्तु। अदर्शनं लोपः। दर्शनं लोपः। अदर्शनं लोपः इति सूत्रम्। प्रथमाध्याये वर्तते, प्रथमपादे वर्तते, षष्टितमं सूत्रम् अस्ति, 60 इति। अस्तु, तत्र किं? लोप इत्यस्य अर्थं विव्रियते। लोपः लोपः इत्युक्ते किम् उच्यते?
अदर्शनं लोपः। अदर्शनं यदस्ति तदेव लोपः। अधुना एतत् पुनः संज्ञासूत्रं वर्तते। लोप इत्युक्ते किम् इति चेत् यदि कश्चन पृच्छति लोपः विधायकं सूत्रं किं, लोपविधायकं सूत्रं किं, चेत् साक्षात् वक्तव्यम् अदर्शनं लोपः। लोप इत्यस्य अर्थः किम् इति उच्यते चेत् अदर्शनं लोपः इति वक्तव्यम्। अवगतम्? अस्तु, अदर्शनं नाम किं तत् पुनः विव्रियते। प्रसक्तस्य अदर्शनं लोपसंज्ञं स्यात्। In simple language, what does adarshanam means, अथवा what does lopa means? Actually, elision is called lopa. This is the term in English, right? Elision. Huh? Okay. Now here again see prasaktasya. प्रसक्तस्य तत्र टिप्पणी वर्तते। प्रसक्तस्य नाम किं? विद्यमानस्य। विद्यमान रहते हुए भी जिसका अदर्शन है। उदाहरणेन स्पष्टं भवति। चिन्तयन्तु, अस्माकं गृहे एकः बालकः वर्तते। बालकः खेलनार्थं क्रीडाङ्गणे गतवान्। यदा सः गतः नाम सः नष्टः वा? तस्य गृहे लोपः भवति। लोपः भवति नाम किं? बालकः तु जगति विद्यते, किन्तु तस्य तत्र किं भवति? अदर्शनं भवति। अवगम्यते खलु? आम् न इति मध्ये मध्ये वक्तव्यम्। आम् आम् आम्। अस्तु, अदर्शनम् इत्युक्ते विद्यमानत्वे अपि यदा दर्शनं न भवति तदा सः लोप इति कथ्यते। एतावता अवगतम्? पुनः अदर्शनं लोपः इत्यस्य अर्थः प्रसक्तस्य। प्रसक्तस्य नाम विद्यमानस्य अदर्शनम। विद्यमान उच्चारण नहीं होता, हाँ, जिसका दर्शन नहीं होता उसको लोप संज्ञक कहा जाता है। उसकी लोप संज्ञा होती है, ऐसा सरल सरल अर्थ। ठीक है। ऐसे वर्ण का क्या प्रयोजन? क्या तो बोलते हैं उसका लोप हो जाएगा। जो जो इत संज्ञक है उसका लोप हो जाता है, तस्य लोपः इत्यनेन। एतावता क्लियर? अधुना पुनः अत्र आगच्छामि। नादयो नाद्यर्थाः इति। आदयो आदर्थाः असं होतं का? नादयः अन् आदि अर्थाः इति तस्य पदच्छेदः। न आदयः। न आदयः नाम किं? माहेश्वराणि 14 माहेश्वराणि सन्ति। प्रत्येकं माहेश्वरसूत्रे तत्र एकः एकः हलन्तवर्णः स्थापितः वर्तते। हाँ, सः न आदि नाम नादि। नादयः तत्र सन्ति। न अस्ति, क अस्ति। एवं प्रत्येकं सूत्रे तत्र एकः एकः हलन्तवर्णः भवति। अस्तु, नादयः सः किमर्थम् इति चेत् अन् आदि अर्थाः, these न क are meant for making an adi pratyahara. Okay, now this pratyahara concept comes. What does pratyahara means? Kindly make a note. Pratyahiyante नाम किं? संक्षिप्यन्ते
वर्णाः इति प्रत्याहारः। यत्र प्रत्याहीयन्ते नाम संक्षिप्तीकरणं क्रियते, टू मेक इट शॉर्ट, राइट। वर्णाः यत्र सप्रत्याहार, उदाहरणं किम्? एकम् उदाहरणं वदामि। अक् इति प्रत्याहारः अस्ति। अक् इति, यदा अहम् अक् इति वदामि चेत् तत्र किं किम् आगच्छति? कः कः वर्णः तत्र आयाति? अ इ उ अ इ अ इ उ ऋ इति। समीचीनं। शेवट लास्ट वर्ण नहीं लेना है ना, न और क। नकारः इत्यादिकं स्वीकरणीयम्। अस्तु, अ इ उ ऋ लृ इति। अच् इत्यस्मिन् प्रत्याहारे कः कः आयाति? कः वर्णः? के वर्णाः? अ इ अ इ उ रु रु ए औ ऐ औच आय वर हाँ, हयवरट् आयाति वा? ऐ औ परे अ इ च उ ऋ लृ ए ओ ऐ औ ऐ औ ऐ औ नाम सर्वे अपि स्वराः अत्र सम्मिलिताः भवन्ति, अत्र स्वीक्रियन्ते सर्वेपि स्वराः। अस्तु, किन्तु अयं प्रत्याहारः कथं निर्मीयते इति चेत् अग्रिमं सूत्रमस्ति, केनापि एकेन वक्तव्यं चेत् तत्र ध्वनिसमस्या न वर्तते, रैट्। आदिरन्तेन सहिता। आदिरन्तेन सहिता आदिरन्तेन सहिता समीचीनम्। आदिरन्तेन सहिता आदिरन्तेन सहिता। हाँ, आदिः अन्तेन सह इता इति चत्वारि पदानि अत्र सन्ति। आदिः अन्तेन सह इता। एतावता क्लियर्? स्पष्टम्? अस्तु, अस्य अर्थः कः? सूत्रं तु अस्ति आदिः अन्तेन सह इता। अधुना प्रत्याहारः कथं निर्मीयते तद्विषये एतत् सूत्रं। सूत्रार्थम् एकवारं पश्यामः। अहं लिखित्वा प्रदर्शयामि। अन्तेन इता सहितः, चिन्तयन्तु, अत्र अ इ उ एण्ड् नकारः विद्यते, अयून् इति वर्तते इति चिन्तयन्तु। अत्र अन्त्यवर्णः कः? अयून् इत्यत्र नकारः। तेन इता सहितः आदिः, आदिः वर्णः कः? अ अ इति अ चेत्, न हाँ, अन्त्य इत् वर्णेन सहितः। तत्र कश्चन ध्वनिः आयाति कश्मीरजी। इदन्तु किन्तु उक्त्वा म्यूट् कुर्वन्तु। किम् आदिरन्तेन सहितः। अन्तेन इता सहित, यस्य इत् संज्ञा वर्तते णकारस्य, तेन इत् संज्ञक वर्णेन सह आदिः वर्णः स्वीकर्तव्यः। कः आदिः? अकारः। तथा च आदिः मध्यगानां, मध्यगानां नाम मध्ये विद्यमानानाम् इ तथा उ इत्यस्यापि स्वीकारः कर्तव्यः, तथा स्वस्य अपि स्वीकारः कर्तव्यः। तेषां का संज्ञा भवति अथवा कः प्रत्याहारः भवति इति चेत् अण् इति प्रत्याहारः। अण् प्रत्याहारः यदा उच्यते तदा किं किं कर्तव्यं? नकार इति आरभ्य आदिवर्णः मध्यगाणां च अण् इति संज्ञा भवति इति अर्थः। सरलः अर्थः। एतावता क्लियर्?
अण ओ इण उण असं पण होईल का? अण् इति अपि भवति, इण् इति अपि भवति। ऊन् इत्यस्य उण प्रयोजनं नास्ति इति कृत्वा तत् त्यक्तुं शक्यते, किन्तु प्रत्याहारः तु कर्तुं शक्यते, किन्तु तस्य किमपि प्रयोजनं स्यात् इति अधिकं महत्त्वपूर्णं भवति इति कृत्वा उन् इत्यस्य साक्षात् तथा प्रयोजनं न भवति, इन् इत्यस्य भवति। तथा सर्वत्र एतावता एतादृशं पश्यामः। अहं सूत्रार्थं पुनः आधिक्येन विवृणोमि। एकं बोर्ड् निमेषमेकम्। एतत् द्रष्टुं शक्यते किल? अत्र लिखामि। अधुना एकमेकं प्रत्याहारम् अत्र पश्यामः। अ इ उन् ऋल् ऋक् ए ओं ऐ औच् अय एवं पर्याप्तम्। अत्र किं कुर्मः, यद्यद् उच्यते प्रक्षते तस्य तस्य प्रत्याहारं भवन्तः अवगच्छन्तु। अहम् अत्र एकं सूत्रं स्वीकरोमि। एङ् इति प्रत्याहारः। एङ् इति प्रत्याहारे इदं सूत्रं कथम् अवगन्तव्यम् इति वदन्तु। अहं वदामि एतत् सूत्रं, भवन्तः अनन्तरं वदन्तु। एङ् इत्यत्र अन्ते विद्यमानः कः अस्ति? ङ। तस्य का संज्ञा भवति? तस्य इत् संज्ञा भवति। केन भवति? केन सूत्रेण भवति? अदर्शनम् हलन्त्यं सूत्रेण भवति। हलन्त्यम् इति सूत्रेण इत् संज्ञा क्रियते। अयं तु उपदेशः अस्ति। उपदेशस्य अन्ते विद्यमानः हल् वर्णः अस्ति ङ। तस्य हलन्त्यम् इति सूत्रेण इत् संज्ञा कृता। अस्तु, इत् संज्ञा कृता, तस्य प्रयोजनं किम्? उच्यते अन्तेन इता सहितः। अत्र अन्तेन इता सहितः आदिः कः? एकारः वर्तते। मध्यगानां के सन्ति? अत्र तु एकः एव विद्यमानः, अन्यत्र तु बहु भविष्यति खलु। अन्तेन इता सहितः आदिः, मध्यगानां पुनः स्वस्य च का संज्ञा भवति? एङ् इति संज्ञा भवति। एङ् इति प्रत्याहारः अनेन निर्मीयते। अस्तु, इदं स्पष्टं। पुनः अग्रे सरामः। अच् इति प्रत्याहारः, पुनः अच् इति प्रत्याहारेण अन्त्य इत् वर्तते चकारः। अन्तेन इता सहित आदिः अकारः। मध्यगानां के सन्ति? इ उ ऋ लृ ए ओ ऐ औ एतेषां सर्वेषां मिलित्वा का संज्ञा भवति? अच् इति संज्ञा भवति। सर्वेषां स्वराणाम् अच् इति अपरा संज्ञा, अथवा सः एव अच् प्रत्याहारः इति नाम्ना ज्ञायते। किमर्थम् अयं प्रत्याहारः निर्मीयते? इदं स्पष्टमस्ति खलु? एतत् सर्वं स्पष्टम्। अस्य आधारेण मया एकं पृष्ठं दर्शितमासीत्। एतत् सर्वम् एवमेव अवगन्तव्यम्। अस्तु, पुनः पश्यामः। अयं प्रत्याहारः किमर्थं निर्मीयते, किमर्थं क्रियते इति चेत् संक्षिप्तीकरणाय। अनेन संक्षेपः क्रियते। अहं यदि
स्वरान् वक्तुम् इच्छामि चेत् ऐउन् रिल्रिक् ए ओङ् ऐ औच् हयवरट् लन् सारी ऐउन् रिल्रिक् ए ओङ् ऐ औच् इति एतावता मया वक्तव्यं भवति सामान्यतया। किन्तु पाणिनि महर्षि प्रत्याहार निर्मितया किं साधयन्ति? ते अच् इति कथयन्ति तावदेव। अच् इति वदनेन इति कथनेन किं भवति? ऐ उन् रिल् रिक् ए ओङ् ऐ औच् एतेषु सूत्रेषु विद्यमानाः सर्वेपि स्वराः अनेन स्वीक्रियन्ते। नाम किम्? अनेन समासः कृतः। समासः नाम संक्षिप्तीकरणं कृतं। सूत्रे यत् लघु भवति तत् सूत्रम् अल्पाक्षरम् असंदिग्धम् इति उच्यते। चेत् सूत्रे सूत्रं लघुपदकं स्यात्, नाम अल्पाक्षरत्वं सूत्रे स्यात् इति कृत्वा अनेन इदं कन्सेप्ट् प्रत्याहार इति कन्सेप्ट् पाणिनिमहर्षिणा अत्र आनीता। एतावता यदि क्लियर् अस्ति चेत् पङ्क्तिं पुनः वदिष्यामि। अन्तेन इता सहितः आदिः मध्यगानां स्वस्य च संज्ञा स्यात्। Now there will be many संज्ञा like हल संज्ञा, अल संज्ञा, खर संज्ञा, जस् संज्ञा। तद् एतम् अनेन एव अवगन्तव्यं। जस् इति उच्यते चेत् अन्ते विद्यमान यः शकारः स इत अस्ति। अन्तेन इता सहित आदिः ज, मध्ये विद्यमानानां बगडद इत्येषां सर्वेषां जस् इति संज्ञा भवति इति अस्य अर्थः। उदाहरणं किम् इति चेत् तैः प्रथमम् उदाहरणं दत्तं यथा अन् इति प्रथमम् उदाहरणं। यथा उक्तम् एज, हाँ, तस्य एव अर्थः अत्र पुनः अ इ उ वर्णानां का संज्ञा भविष्यति? अण् इति संज्ञा। अस्तु, एकम् उदाहरणम्। एवं in the same way, in the same manner you can make अच् प्रत्याहार, हल प्रत्याहार, अल प्रत्याहार। यदा अच् वदामः तदा सर्वेपि स्वराः तत्र स्वीक्रियन्ते। यदा हल उच्यते चेत् किं स्वीक्रियते? हल इति उच्चारणेन व्यञ्जनानि पर्यन्तं, नाम सर्वाण्यपि तत्र व्यञ्जनानि हल इति शब्देन स्वीक्रियन्ते। पश्यन्तु कियत् ह्रस्वं कृतं तैः। हाँ, अल इति उच्चारणेन किं भवति? अतः ल पर्यन्तं। नाम सर्वेपि वर्णाः अल् इति कर्थनेन स्वीक्रियन्ते। नाम तत्र उच्चारणमेव न कर्तव्यम्, अल् इति वक्तव्यं। शब्दद्वयं, वर्णद्वयमेव। अच् अल् अल्। हाँ, एते तु उदाहरणं। तथा बहवः तथा प्रत्याहाराः अत्र आगमिष्यन्ति। अस्तु, अधुना अग्रिमं विषयं प्रति गच्छामः। अस्तु, अत्र अच् इति उक्तम्। अच् मध्ये सर्वेपि स्वराः आगच्छन्ति, सर्वेपि स्वराः। अधुना अच् इत्यत्र विद्यमानाः सर्वेपि स्वराः ह्रस्व, दीर्घ, प्लुत संज्ञकाः भवन्ति। तद्विषये इदं सूत्रम् आयाति। अग्रिमं सूत्रम् अस्ति। तस्य सूत्रस्य संज्ञासूत्रम् अस्ति। संज्ञासूत्रं का संज्ञा विधाय केषाम् अथवा कां संज्ञाम् इदं विदधाति चेत् ह्रस्वः कः, दीर्घः कः अथवा प्लुतः कः इति अनेन सूत्रेण प्रतिपाद्यते। कः ह्रस्वः वर्णः, कः दीर्घः वर्णः, कः प्लुतः इति संज्ञां प्रतिपादयति इदं सूत्रम्। अस्तु, कश्चन एकः वदेत् उकालो ज्रस्वदीर्घप्लुतः। उकालो जस्वदीर्घप्लुतः। ज्रस्वदीर्घप्लुतः। अस्तु, समीचीनम्। अयं
इदं सूत्रमस्ति तस्य पदच्छेदं कृत्वा वदामि, तेन सम्यक् अवगमनं भविष्यति। उकालः अच् ह्रस्वः दीर्घः प्लुतः अथवा ह्रस्व दीर्घ प्लुतः। अच् इत्यत्र विद्यमानाः ये स्वराः तेषां ह्रस्व दीर्घ प्लुतः इति संज्ञा भवति। किन्तु कस्य आधारेण भवति इति प्रश्नः अवशिष्यते चेत् पाणिनिमहर्षि ये भवन्ति, ये ऋषयः भवन्ति, ते क्रान्तदर्शिनः भवन्ति, ते सर्वं पश्यन्ति। अस्माकं सदृशाः, अस्माकं सदृशे, अस्माकं नाम सामीप्ये यदि कश्चन मुर्गी पता है ना, पाणिनि महर्षि ने क्या ऑब्जर्व किया, उनके सामने कोई मुर्गा था, हेन मुर्गा, यानी कि एक तो मुर्गी, वी कैन से मुर्गी also because it makes some noise. What noise it makes, you know? He pronounced some kind of कू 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 ऐसा कुछ उसका आवाज आता है। यदि ऑब्जर्व करते हो ना, ये तो उसकी बिगिनिंग होती है, लेकिन वो कू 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 ऐसा करके पहले ह्रस्व बोलता है, बाद में दीर्घ बोलता है, बाद में प्लुत वाला स्वर उसका आता है। एक बार फिर से ऑब्जर्व करिएगा जब जब समय मिले, यदि मुर्गी आपको दिखने को मिले तो मुर्गी देखो, हाँ उसको ठीक है, चलो। तो बोलते हैं उकालः, इट मेक्स अ नॉइज लाइक ऊ ऊ ऊ, ऐसा करके उसका कुछ नॉइज आता है। यदि नेट मध्ये किमपि द्रक्ष्यते चेत् अहं प्रेषयामि समूहे तादृशः उच्चारणम्। अस्तु, सः ऊ, यः प्रथमः ऊ विद्यते सः ह्रस्वः, तथा द्वितीयः अपरः यत्र ऊ वर्तते सः द्वितीयः दीर्घः, ततः तृतीयं यद् वर्तते सः प्लूतः इति तस्य तैः उक्तम् उकालः इति। उकालः नाम किम्? उ इव कालः यस्य अचः, येषाम् अचः ते क्रमेण ह्रस्व दीर्घ प्लुत संज्ञकाः भवन्ति इति अर्थः। फिर से सिंपल करके बताता हूँ। उ ऊ ऊ, इसको क्या बोलेंगे हम? उकाल बोलेंगे। ऊ काल, ऊ के समान काल वाले, ठीक है। इनके समान जो भी अच है, नाम आ, पहला जो है उसकी ह्रस्व संज्ञा, दूसरा जो है उसकी दीर्घ संज्ञा, तीसरा जो है उसकी प्लुत संज्ञा। उसके समान जितने भी स्वर है, तो चाहे ऊ हो, चाहे ई हो, चाहे ए हो, उनकी उस काल के अनुसार, ऊ के अनुसार उनकी भी संज्ञा होगी। ऊ काल के अनुसार उसकी भी ह्रस्व संज्ञा होगी, प्लुत संज्ञा होगी, दीर्घ संज्ञा होगी। अस्तु, अस्मिन् ह्रस्व दीर्घ प्लुत विषये पुनः एकः श्लोकः विद्यते, तं लिखन्तु। एकमात्रो भवेद् ह्रस्वः, एकमात्रो भवेद् ह्रस्वः, द्विमात्रो दीर्घ उच्यते। त्रिमात्रस्तु प्लुतो ज्ञेयः, व्यञ्जनश्चार्धमात्रकम्। यस्य एकमात्रा भवति सः ह्रस्वः, यस्य उच्चारणकालः द्विमात्रिकः तस्य दीर्घसंज्ञा, यस्य उच्चारणकालः त्रिमात्रिकः
तस्य प्लूत संज्ञा यह यस्य उच्चारण कालः केवल अर्धमात्रा तस्य व्यञ्जनं तद्व्यञ्जनं भवति। अस्तु सूत्रं प्रति आगच्छन्तु। उकालः इति तद्विषये उच्यते उश्च ह्रस्व उकारः ऊश्च दीर्घ उकारः ऊश्च यत्र यत्र त्रि इति पदं स्थाप्यते तत् प्लूत इति संज्ञया ज्ञायते। एतेषां सर्वेषां मिलित्वा यदि गुरुः शब्दं चालयामः गुरुः गुरु गुरवः तथैव यदि उ इति शब्दं चालयामः चेत् ऊः ऊ वः इति बहुवचनान्तं रूपं भवति तैः वः इति शब्दः प्रयुक्तः। अस्तु तस्य यदि षष्ठीं विभक्तिं पश्यामः चेत् वाम नाम उकारवर्णानां सदृशां कालः इव कालः यस्य उ इसके समान जिन जिन का काल है सह अच सह अकारः अथवा सह उकारः इकारः एकारः ओकारः सर्वेपि अच अत्र संगृह्यन्ते। तेषां क्रमेण यदि सः ऊ समान अस्ति चेत् तस्य ह्रस्वसंज्ञा यदि सः ऊ समान वर्तते चेत् तस्य दीर्घसंज्ञा सः यदि ऊ समान वर्तते तस्य प्लुतसंज्ञा भवति इति सरलः अर्थः। एतावता क्लियर् स्पष्टं। यदि किमपि समस्या वर्तते चेत् अत्र वयं विरमामः। तत्पूर्वं यदि समस्याः वर्तन्ते चेत् निमेषद्वयमस्ति पृच्छन्तु। यत्किमपि प्रष्टव्यम् अस्ति पृच्छन्तु। न समस्या एव नास्ति। अरे वाह सर्वे पंडिताः अस्ति सर्वे पंडिताः अभवन् अथवा सन्ति एव। अस्तु चेत् समीचीनं। यदि समस्याः भवन्ति पुनः एकवारम् अवलोकनं कुर्मः। यदि तत्र क्लिष्टता अनुभूयते समूहमध्ये चर्चां कुर्वन्तु नो चेत् पुनः श्वः अहं बोधयिष्यामि। एतावता अलं पूर्णमदः कुर्मः शान्तिमन्त्रम्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ प्रणामाः। धन्यवाद। धन्यवाद महोदय।